नवदोस्माभिः आरभ्यते। ओम विश्वं दर्पणदृश्यमाननगरी तुल्यं निजान्तर्गतं पश्यन्नात्मनि मायया बहिर्बोधभूतं यथा निद्रया यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयं तस्मै श्रीगुरुमूर्तये नमः। इदं श्रीदक्षिणामूर्तये। श्रीराम। यद्य किमासीत् भाष्यं भाष्योत्तरा वृत्तिकारेण ननु उपनयनं प्रत्यङ्गत्वेन उद्देश्य अध्यापनयस्य अत्र अध्यापकत्वम् अध्ययने निष्ठापकं भवति। अध्ययनेन पाणिनिसूत्र अधीयेत इति पदम् एतावता व्याख्यातमासीत्। अग्रे पठ्यतां यः अस्माभिः क्रियाफलस्य कर्तृगामितायां नयतेः आत्मनेपदस्य स्वरितञ्जित इत्यादि सूत्रेणैव सिद्धत्वात् ननु उपनयनं प्रत्यङ्गित्वेन उद्देश्यस्य अध्यापनस्य तत्फलस्य आचार्यकस्य च कर्तृगतत्वेपि तस्य अध्यापनङ्गतायां द्वारभूतोपनयन जन्यसंस्कारस्य अकर्तृगतत्वात् आत्मनेपदमुपपद्यते इति चेन्न यत् प्रधानं फलमुद्देश्य क्रियारम्भः तस्य कर्तृगतत्व अकर्तृगतत्वयोः एव पदव्यवस्था प्रकरण विषयत्वात् अतएव वृत्तिकारेण स्वरितञ्जित इत्यादि सूत्रे यस्य कस्यचित् फलस्य कर्तृगामित्वमात्रेण आत्मनेपद विधाने यजन्ति याजकाः पचन्ति पाचकाः इत्यत्र आत्मनेपदं स्यात् तत्रापि दक्षिणादेः कर्तृगामित्वादि कर्तृगामित्वात् इत्याशंका निराकरणाय उक्तं फलं प्रधानभूतं किमर्थमसौ क्रिया आरभ्यते क्रियाया फलं प्रधानभूतं यदर्थमसौ क्रिया आरभ्यते कर्म ये नहीं अत्र क्रियायाः फलं प्रधानभूतं यदर्थम् असौ क्रिया आरभ्यते हरिणा भर्तृहरिणा भर्तृहरिणा च उक्तं भर्तृहरिणा च उक्तं यस्यार्थस्य प्रसिद्ध्यर्थम् आरभ्यन्ते पदादयः तत्प्रधानं फलं तेषां न लाभादिप्रयोजनम् अत्र क्रियायाः फलं प्रधानभूतं यदर्थमसौ क्रिया आरभ्य ये उपनयीत इति पदस्य तं वेदम् अध्यापयेत् अधीयेत इत्यस्य किम् आत्मनेपदत्वं वादिना आक्षिप्यते। तत्समाधानाय एवं युक्तिः दीयते यत् तत्प्रधानं फलं तेषां न लाभात् इति प्रयोजनम् अतएव च भट्टपादैः तथा कामो वर्थसंयोगा इति तार्तीय अधिकरणे
यदि कामयेत वर्षुकः पर्जन्यः स्यादिति नीचैः सदो मिनुया सदो मिनुयात् इत्युपन्यस्तम् सदो तार्कीयाधिकरणे तृतीयाध्याय संबंधी अन्यधिकारः तार्तीयाधिकरणम् सदा उपन्यस्तं सदोमानगुणफलम् अध्वर्युगामी सदोमानस्य अवयवत्वात् सदः सदो मिनुयादिति उपन्यस्तं यदि कामयेति नीचैः सदो मिनुयात् इति समानाधिकरण्येन कामस्य सदोमान कर्तृगतत्वात् कर्तृगतत्वावगमादिति पूर्वपक्षं कृत्वा क्रियाफलस्य अध्वर्युयुगत्वे डुमिय प्रक्षेपण इति धातोः ञित्वेन आत्मनेपदं स्यादिति परस्मैपदश्रुत्या अध्वर्युव्यापारस्य पारार्थ्य प्रतीतेः यजमानगतम् एव फलम् पारार्थ्य प्रतीते तत्र परस्मैपदं भविष्यति अत्र प्रक्षेपणार्थ डुमिय धातु श्रुतिबलात् यदि कामयेत् यजमान इत्यध्याहारेण वाक्यबोधोपपत्तेरिति सिद्धान्तितम् यदि अत्र उद्देश्यफलं कर्तृगामित्वेऽपि द्वारभूतस्य संस्कारस्य अकर्तृगामित्वमात्रेण आत्मनेपदं समर्थ्येत तदा अत्रापि वृष्टिफलस्य अध्वर्युगामित्वेऽपि नीचैः सदोगतत्वमात्रेण परस्मैपदश्रुतिः समर्थिता स्यात् इति तया वाक्यबाधो न स्यात् तस्मात् फलत्व असंभवात् किमर्थं वा वयम् उपनयनेन संस्कृता इति संस्कारस्य किमर्थं वयम् उपनयनेन संस्कृता इति संस्कारस्य कैमर्थ्यक्य आकांक्षायाम् अर्थज्ञानफलमध्ययनमेव तस्योद्देश्यं फलमिति युक्तम् न तु आचार्यकफलकम् अध्यापनम् अध्यापनम् तत्र अकर्तृ अभिप्रायार्थ आत्मनेपदश्रुति विरोधात् एतेन तमध्यापयीत अष्टवर्षं ब्राह्मणम् उपनयीत तम् अध्यापयेत तमध्यापयीत इत्यादि तत्शब्दपरामृष्टस्य उपनीतस्य तप्ते पयसि दध्यानयति सा वैश्वदेवम् इक्षे वैश्वदेव आमिक्षे इत्यत्र आमिक्षे यत्र यदि उपयुक्त उपनयन संस्कार पूर्वकस्य स्वाध्यायुध्येतव्य इति स्वमिति प्रयुक्ततया नित्यप्राप्तस्य नियमोपासिताचार्य मुखलब्धाक्षरग्रहण रूपस्य नियमोपासितः गुरुकुलवासादि नियमः गुरुकुलवासादि नियम उपासित आचार्य मुखलब्धाक्षरग्रहण रूपस्य अर्थज्ञानफलस्य वेदाध्ययनस्य ब्रह्मविचारात् पूर्वभावित्वं युक्तम् एतावता स्वमतं सिद्धान्तितं धर्मब्रह्मणोरपि वेदैकसिद्धत्वात् अनधीतवेदस्य तद्विचारानुपपत्तेः ततः केवलाध्ययनानन्तरं ब्रह्मविचार इति चेत् तत्र तत् पूर्वपक्षः पश्चात् विचार्यते इदानीं शिवार्गमणिदीपिकाम् आलोकयिष्यामः परामृष्टस्य दधियानयन संस्कृतस्य पयसो दधि संसर्गाद् घनीभावं प्राप्य आमिक्षापदवाच्यताम् अवगतस्य वैश्वदेवयागेन एव ध्यापनेन सम्बन्धावगमाद् उपनयनस्य तदङ्गत्वम् इति निरस्तम्। ये क्वचित् वैश्वदेवयागेन इव यथा विश्वजिता यजेत इत्यादिवत् अध्यापनेन सम्बन्धावगमात्
उपनयनस्य तदङ्गत्वम् इति निरस्तम्। कुशलेन तक्षणारथं निर्मापयति इत्यत्र लक्षणकौशलस्य रथनिर्माणैवाध्ययने अग्रे अध्ययने प्रयोज्य व्यापारे इव उपनयनस्य एवोपनयन संस्कारस्य विनियोग इत्युपपत्तेः प्रयोजन अध्ययने प्रयोजन व्यापारः कुशलेन तक्षणारथं निर्मापयति इत्यत्र तत्कौशलस्य रथनिर्माण इव अध्ययने प्रयोज्य व्यापार एव उपनयन संस्कारस्य विनियोग इति उपपत्तेः। एतेन उपनीयतु यः शिष्यम् इति अग्रे ये मनु संहितायां स्मृतिगतत्वात् स्मृतिगत गत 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 स्मृतिगत कत्वा प्रत्यय उपनीय उपनीयतु यः शिष्यं वेदान् अध्यापयेत् इति यत् लिखितं तत्र उपनीय एव वेदम् अध्यापयेत्। स्मृतिगत कत्वा श्रुत्योपनयनात् श्रुत्या उपनयनाध्यापनयोः समानकर्तृत्वं श्रुत्योपनयनाध्यापनयोः यः उपनयति यः उपनयनं करोति येन उपनीयते तेनैव अध्याप्यते। समानकर्तृत्वम् अवगम्यते तच्च नैकप्रयोगतां विना इति प्रयोगैक्येन एकप्रयोगेन उपनयनस्य अध्यापनाङ्गतिः। तत्र उपनयनस्य अध्यापनाङ्गत्वसिद्धिः भङ्ग्याध्ययनाङ्गत्वपि सिद्धिः। अध्यापयेति यद्यपि प्रयोगैक्यं तयोः समप्राधान्ये वैपरीत्येन अंगाङ्गभावे च संभवति तथापि उपनेयासक्तिं सम्पाद्य तदीयेन अध्ययनेन अध्यापनं निरवर्तयितुं क्षमम् इति दृष्टद्वारसत्वाद् उपनयनस्य अध्यापनाङ्गत्वेनैव प्रयोगैक्यनिर्वाहो युक्त इत्यपि निरस्तम्। तो ये वादिना यत् पुरा आक्षिप्तम् उपनयनम् उपनेयासक्तिं सम्पाद्य तदीयेन अध्ययनेन अध्यापनं निर्वर्तयितुं क्षमम्। दृष्टद्वारसत्वात् उपनयनस्य अध्यापनाङ्गत्वेनैव प्रयोगैक्यनिर्वाहो युक्ता। प्रयोगैक्य एक प्रयोगः निर्वाहः यद् भवति उपनयनस्य अध्यापनाङ्गत्वेन तत्र इत्यपि निरस्तम्। तथापि उपनेयासक्तिं सम्पाद्य तदीयेन अध्ययनेन उपनीतस्य अध्ययनेन अध्यापनं निर्वर्तयितुं क्षमम्। अतः प्रयोगैक्यनिर्वाहः युक्त इत्यपि निरस्तम्। अत्र अध्यापकेन यत् आचार्येण यद् उपनयनं कृतं तद् उपनयनमपि निरस्तरीकृतं वा? नैकप्रयोगतां विना इति प्रयोगैक्येन उपनयनस्य अध्यापनाङ्गत्वसिद्धिः। तत्र प्रयोगैक्यनिर्वाहः अन्यया रीत्यापि भवति यतोहि तदीयेन अध्ययनेन उपनयनासक्तिं सम्पाद्य उपनयनं तथापि उपनयनम् उपनेयासक्तिं सम्पाद्य तदीयेन अध्ययनेन अध्यापनं निर्वर्तयितुं क्षमम् इति दृष्टद्वारसत्वात् उपनयनस्य अध्यापनाङ्गत्वेनैव प्रयोगैक्यनिर्वाहः पुरा युक्तिः उपनीतेन उपनय्याम् इत्यादिवत्। आचार्येण उपनीत इति तदपि निरसनम् अत्र। तो अन्यरीत्या यदि प्रयोगैक्यं कश्चित् साध्यते इति चेत् तच्च निरस्तम्। न हि श्रुत्यवगतम् उपनयनस्य अध्ययनाङ्गत्वं यत् शब्दयोगाद् अनुवादस्वरूपया स्मृत्या बाधितुं शक्यते। श्रुतिगत उपनयनस्य अध्ययनाङ्गत्वं यत् शब्दयोगाद्
अनुवादस्वरूपतया स्मृत्या बाधितुं शक्यते। तो श्रुत्या यत् उपनयनस्य यत् अध्ययनाङ्गत्वं यत् वेदेन प्रोक्तं तत् यत् शब्दयोगाद् अनुवाद यत् शब्दः अत्र वेदान् उपनीयतु यः शिष्यः इत्यादि स्मृतिवाक्ये यद् भवति स्वरूपया स्मृत्या बाधितुं तन्न शक्यते। अतः कत्वा प्रत्ययो दर्शपूर्णमासाभ्याम् इष्ट्वा सोमेन यजेत इत्यत्र कत्वा प्रत्यये इव पौर्वापर्यमात्र विषयतया नेतव्यः। तस्मात् स्थितमेतत् पुनः उपनेयार्थत्वेन श्रुतम् उपनयनम् अध्ययनाङ्गं नाध्यापनाङ्गम् इति। तस्मात् उपनेय अर्थत्वेन श्रुतम् उपनयनम् अध्ययनाङ्गं अध्यापनाङ्गं। तो अनेन अध्यापनाङ्गं नास्ति इत्यनेन अध्यापकः अनुपनीतः अपि स्यात् इति नास्ति प्रसङ्गः। अध्यापकेन यद् अधीतं तत् उपनीतेन अध्यापनेन उपनीय अर्थात् कृत्वा उपनयनानन्तरम् एव अधीतं भविष्यति। तो अत्र प्रयोगैक्यम् एकस्मिन् एव भवति। माणवकम् उपनीय वेदान् अध्यापयेत्। अच्छा, तस्मात् स्थितमेतद् उपनयनेन अर्थत्वेन श्रुतम् उपनयनम् अध्याङ्गं नाध्यापनाङ्गम्। अध्यापनाङ्गम् उपनयनम् अत्र नाभिप्रेतं किन्तु अध्ययनाङ्गम् इतोपि उपनयनम् अध्ययनाङ्गम् इत्यभिप्रेत्य विशेषैः अष्टवर्षत्वात् अत्र अष्टवर्षत्वात् इत्यादि शब्देन काम्यकल्प रूपाणि अष्टत्वादीनि गृह्यन्ते। काम्यकल्पाः स्मर्यन्ते गर्भाष्टमेषु ब्राह्मणमुपनयीत, गर्भे एकादशेषु राजन्यं, गर्भद्वादशेषु वैश्यम् इति प्रकृत्य अत्र काम्यानि। सप्तमे वर्चस कामम्, अष्टम आयुष्कामं, नवमे तेजस्कामम्। ये भवतां यत्र शाखी आपस्तम्भः अत्र उदाहृतम् अस्ति। अस्माकं सूत्रे कात्यायन श्रौतसूत्रे तु ब्रह्मवर्चस्विता वर्चसकामः अष्टमे, आयुष्कामः नवमे, तेजस्कामः दशमे, अन्यादिकामः एकादशे, इंद्रियकामं द्वादशे पशुकामः। एवं कामना भेदेन अपि आयुभेदः एकस्मिन्। यदि ब्राह्मणः तर्हि ब्रह्मवर्चस्कामः एव भविष्यति। सप्तमः। अत्र उपनयनाश्रिता ये वयोविशेषलक्षणागुणाः तेषाम् उपनेयार्थत्वात् तदाश्रय प्रधानभूत उपनयनफलस्यापि फलत्वेन तादर्थ्यं वक्तव्यम्। उपनेयार्थस्य अध्ययनस्यैव उपनयनमङ्गम् इति सिद्ध्यति। एतावता अध्ययनस्यैव उपनयनम् अङ्गम् इति सिद्ध्यति। उपनयनम् अध्ययनस्यैव अङ्गम् इति। तथा कामोऽर्थसंयोगादिति जैमिनी इत्यधिकरणे प्रधान गुणफलयोर एकाश्रयत्व नियमौत्सर्गिकम् अवलम्ब्य परैः सिद्धान्तितम्। परैः वादिभिः अग्रे पठ्यताम्। उक्तं हि नयविवेके तदधिकरणसिद्धान्ते साङ्गकर्मण्यधिकृतस्य सर्वत्र प्राधान्यमुत्सर्ग इति गुणफलमपि तस्यैवेति। तस्मात् काम्योपनयन कल्पपर्यालोचनयापि उपनयन मध्य अध्ययनाङ्गं सिद्ध्यति इति भावः। अध्ययनाङ्गम् इति सिद्ध्यति इति भावः। तत्र ये उपनयनमात्रेणैव तत्र ब्रह्मवर्चस्ता आयुः तेजः और अन्न इंद्रिय इत्यादीनां लाभः उपनयन पशुः उपनयनेनैव न प्राप्स्यन्ते। उपनीय अधीत्य तस्य एवं विधा साफल्यं भविष्यति। अवान्तरफलम् एतत्। अवान्तरफलानि सन्ति। आपाततः
परैः नैविवेके तदधिकरणसिद्धान्ते साङ्गकर्मणि अधिकृत्य अधिकृतस्य सर्वत्र प्राधान्यम् उत्सर्ग इति गुणफलम् अपि तस्य एव उपनेयस्य उपनयनस्य तस्मात् काम्योपनयनकल्पपर्यालोचनया अपि अध्ययनाङ्गं सिद्ध्यति इति भावः। उपनयनम् अध्ययनाङ्गम् एव तावत् काम्यपर्यालोचनया अपि अध्ययनाङ्गं तु नूनं आदौ अध्ययनाङ्गं तदनन्तरं वर्ण वयः इत्यादि भेदेन तत् कल्पोक्तं कस्मिन् नहीं कल्पे आसीत् कस्मिंश्चित् कल्पे आपस्तम्भकल्पे आपस्तम्भधर्मसूत्रे किंच अष्टवर्षत्वात् इत्यादि शब्देन त्रैवर्णिकानां नित्यकल्परूपाणि अष्टत्वैकादश वर्षत्वा 12 वर्षत्वानि गृह्यन्ते। तत् कीर्तनम् उपनयनस्य नित्यत्वख्यापनेन तत्प्रधानभूतस्य अध्ययनस्य नित्यत्वप्रदर्शनाय नित्यविधि उपनयनस्य नित्यत्वख्यापनेन तत्प्रधानभूतस्य अध्ययनस्य नित्यत्वप्रदर्शनाय तत्प्रदर्शनं च अध्ययनस्य अध्यापनविधिप्रयुक्तत्वे नित्यानित्य विरोधस्य अग्रिमविशेषेण स्फुरयिष्यमाण उपपादनाय एतावता उपनयनस्य अध्ययनाङ्गत्वं साधितम्। तत्प्रदर्शनं च अध्ययनस्य अध्यापनविधिप्रयुक्ते नित्यानित्यसंयोगविरोधस्य नित्यविधिः नित्यख्याप उपनयनं नित्यकल्परूप तत् अध्ययनस्य नित्यत्वप्रदर्शनाय तत्प्रदर्शनं अध्ययनस्य स्फुरयिष्यमाणस्य उपपादनाय एवं उपनयनस्य अध्ययनाङ्गत्वे सति विहिताध्ययनस्य अध्यापनविधिप्रयुक्तत्वासम्भवात् स्वविधिप्रयुक्तम् एव अध्ययनम् इति सिद्धम्। स्वविधिप्रयुक्तम् एव अध्ययनम् अध्ययनस्य स्वविधिप्रयुक्तस्य इति दर्शयितुं स्वविधिप्रयुक्ततया नित्यप्राप्तस्य इति विशेषणम्। स्वविधिप्रयुक्ततया नित्यप्राप्तस्य नियमोपासिताचार्य इदानीं नित्यप्राप्त इति मीमांसितम्। नित्यप्राप्तस्य नियमोपासित इदानीं नियमोपासित अध्ययनं हि नित्यं तदङ्गस्य उपनयनस्य नित्यत्वात् अत ऊर्ध्वं त्रयोप्येते यथा कालं संस्कृताः सावित्री विगर्हिता यो नधीत्य द्विजो वेदान् यत् अन्यत्र कुरुते श्रमं सजीवन्नेव श्रुतत्वम् आशु गच्छति सान्वयः इति तदभावे दोषवर्णनात् अतोर्ध्वं त्रयोप्येते यथा कालम संस्कृताः यथा कालम असंस्कृताः अतोर्ध्वं सावित्री पतिता ये येषां तद् न भवति ते यथा कालं ये न अनुपनीता त्रयोप्येते यथा कालं संस्कृता सावित्री पतिता व्रात्या भवन्त्यार्य विगर्हिता। सावित्री पतिताः पतिसावित्रा व्रात्याः आर्य विगर्हिता एवं त्रिविधा भवन्ति। ये यथा कालं संस्कृता ये समयेन न उपनीताः यत्र तो ये अस्य कालातिक्रमणस्य प्रायश्चित्तं विधाय पुनः उपनयनं विधीयते। दक्षिणे एवं भवति किं भवत्शाखी भवति कालातीतमपि व्यवस्था वर्तते। कालातिक्रमणस्य प्रायश्चित्तं तत्र ब्राह्मणेभ्यः प्रायश्चित्तं हुत्वा ब्राह्मणेभ्यः पात्राणि दीयन्ते पश्चात्
षोडशवर्षात् वा ब्रह्मचारी इति षोडशवर्षात् पूर्वं अपरं प्रायश्चित्तस्य विधिरपि नास्ति। यो नधीत्य द्विजो वेदान्यन्यत्र कुरुते श्रमं यतो हि वेदाध्ययनं तु नूनं स्यादेव। तो वेदान् अधीत्य अन्यत्र नाम वेद व्यतिरिक्ते यः श्रमं करोति तर्क व्याकरणादिषु एव स जीवेनैव शूद्रत्वम् आशु गच्छति सान्वयः इति तदभावे उपनयनाभावे यद्वा यथा काल संस्काराभावे दोषवर्णनात् अध्यापन विधिस्तु काम्य इति अंगीक्रियते। एवं च तत्र ग्रामे जनपदे वा धनवत्वादि हेतुभिराचार्यक कामो न स्यात् सन् वा कश्चित् उपनीय अध्यापयितुं प्रवृत्तः प्रव्रजनादि हेतुभिर्निवृत्ताध्यापन विधि संबंध स्यात् तदा तद्ग्राम जनपदवासिनाम् अध्ययनस्य तेन तेनाचार्येण उपनीतानाम् एकदेशम् अध्यापितानाम् एकदेशान्तराध्ययनस्य च कथं निवृत्तिः स्यात्। यत्र यत् पुरा एक किम् आसीत् पुरा प्रयोगैक्य निर्वाहे अत्र आशंका क्रियते अध्यापन विधिस्तु काम्य इति अंगीक्रियते। अध्ययन विधिस्तु नित्य प्राप्तस्य स्वाध्यायो ध्येतव्यः इति नित्य प्राप्त विधि। अध्यापन विधिः तत्र ग्रामे जनपदे वा धनवत्वादि हेतुभिराचार्यक कामो न स्यात्। कश्चित् आचार्यः वृत्तिकर्षितः कामात् क्वचित् अन्यत्र प्रस्थितः उपनेतारः कश्चित् धनवत्वादि हेतुभिः आचार्यक कामो न स्यात् सन् वा कश्चित् उपनीता अध्यापयितुं प्रवृत्तः कश्चित् उपनीय यदा केचन विद्वांसः उपनीय अंतराले ते निर्विण्णाः ते यतयः भवन्ति अध्यापयितुं प्रवृत्तः प्रव्रजनादि हेतुभिः निवृत्ताध्यापन विधि संबंधः स्यात्। ननु अध्ययन विधि निवृत्त अध्यापन विधि संबंध स्यात् तदा तद्ग्राम जनपदवासिनाम् अध्ययनस्य तेन तेनाचार्येण उपनीतानाम् एकदेशम् अध्यापितानाम् दिवाकर महाभाग तत्र यदि वृत्तिकर्षितः आचार्यः तत्र उपनेतारः न सन्ति यदि उपनीय अध्यापयन् एव अन्तराले कश्चित् प्रव्रजितः प्रव्रजनादि हेतुना तदा तद्ग्राम जनपदवासिनाम् अध्ययनस्य तेन तेनाचार्येण उपनीतानाम् एकदेशम् अध्यापितानाम् एकदेशान्तराध्ययनस्य च कथं निवृत्तिः स्यात् यत्र शंका क्रियते। जी तस्मात् स्वविधि प्रयुक्तत्वम् एव अध्ययनस्य अंगीकरणीयम् इति भावः। अध्ययनस्य अंगीकरणम् ननु अध्ययन विधेः सर्वशाखा विषयत्वे स्वविधिनाप्यध्ययनस्य प्रयुक्तिर्न भवति न संभवति अशक्या अनुष्ठानत्वाद् इत्याशंक्य स्वशाखा मात्र विषयो अध्ययन विधि न तो सर्वशाखा विषय इति दर्शयितुं स्वाध्यायो ध्येतव्यः इति अध्येतव्य इति अध्ययन विधिरुदारतः। स्वविधि प्रयुक्त नित्य प्राप्तस्य नियमोपासित आचार्य तत्र सर्वस्य कस्मिंश्चित् सूत्रे वराहग्रह्य सूत्रादौ ग्रह्यसूत्रे प्रतिवेद उपनयनं भवति। अष्टवर्षे यद्भवति तद् ऋग्वेदे उपनयनं भवति। तदनन्तरं ऋग्वेदम् अधीत्य यजुर्वेदे पुनः उपनीयते तदनन्तरं पुनः सामवेदे उपनयनं भवति।
तो तन्न शक्यते यदि इतोपि तस्य स्वविधित्व अध्ययनं यावत् अशक्य स्वविधिना सर्वशाखाविषयत्वे स्वविधिना अपि अध्ययनस्य प्रवृत्तिर्न सम्भवति अशक्यानुष्ठानत्वाद् इत्याशङ्क्य अशक्यानुष्ठानत्वाद् इत्याशङ्क्य अशक्यानुष्ठानत्वाद् इत्याशङ्क्य स्वशाखा मातृविषयो अध्ययन विधिः। अध्ययन विधिः पुरा प्रोक्तं स्वाध्यायो ध्येतव्यः तद्भवति केवलं स्वशाखा मात्रस्य अध्ययन विधिः। जी न तो सर्वशाखा विषयः। तो एकस्यैव वेदस्य ऋगादिषु शाखान्तराणाम् अध्ययनं स्वाध्यायो ध्येतव्यः इत्यनेन न विधीयते। इतोपि तस्य स्वविधि प्रयुक्तत्वम् अंगीकरणीयम् इति अभिप्रेत्य विशेषयते नियमोपासिता। तत्र नियमोपासित अध्ययनानन्तरं किं भवति नियमोपासित गुरुकुलवासादि नियमानां पालनं भवति। नियमोपासित अयमाशित अध्ययनं तावद् यावद् वेद समाप्ति आचार्याधीनेन स्मृतियुक्त शुश्रूषादि नियमैः तदुपासनापरेण च सता यथा तदुच्चारणं स्वरवर्णादि भ्रंशराहित्येन कर्तव्यम् अतिक्लेशसाध्यम्। अध्ययनं गुरोः सकाशात् स्मृतियुक्त शुश्रूषादि नियमैः तदुपासनापरेण। श्रौत नियमास्तु तद्वदेव स आपोषानि और किं भवति समिद्धम् आहार दिवा न स्वाप्सी इत्यादि नियमाः सन्ति श्रौतान्। स्मृत्युक्ता गुरोः शुश्रूषणम् इत्यादि स्मार्तं भवति। नियमैः तदुपासनापरेण च सता यथा तदुच्चारणं स्वरवर्णादि भ्रंशराहित्येन कर्तव्यम् अतिक्लेशसाध्यम्। एकैकं वर्ण उच्चारण प्रत्युच्चारण रीत्या तत्र अक्षरग्रहणं भवति। तस्य प्राप्तस्य नित्यप्राप्तस्य नियम उपासिताचार्य मुखलब्धाक्षरग्रहणरूपस्य आचार्य स्वर भ्रंशराहित्येन कर्तव्यम् अतिक्लेशसाध्यम्। नियमोपासिताचार्य नियमेन आचार्योपासनं। अस्मिन् कथमन्य पुरुषगामी आचार्यक सिद्ध्यर्थम् अन्यः प्रवर्तेत। कस्मिन् अन्य पुरुषगामी आचार्यक सिद्ध्यर्थम् अन्यः प्रवर्तेत कथं तस्मै दक्षिणां दद्यात्। तो एक ये प्रयोगैक्य इत्यत् निर्वाहः भवति। एव आचार्यः एकं माणवकम् उपनीय अध्यापयेत्। नानासु सत्सु पुरा प्रव्रजनादि हेतुः क्वचित् आचार्याणाम् अभावे अन्येन उपनीतः अन्यस्य सकाशात् यः अध्ययनादिकं करोति एवम् आचार्याणाम् आगमेपि आचार्यनानात्वं निषिद्धम्। स्मृत्युक्त शुश्रूषादीनि अतः कस्मिन् अन्य पुरुषगामी आचार्यक सिद्ध्यर्थम् अन्यः प्रवर्तेत कथं च तस्मै दक्षिणां दद्यात्। आचार्याय प्रियं धनम् आहृत्य मा व्यवच्छेत्सीः इत्युक्ते कमाचार्यं प्रियं धनम् आहृत्य दद्यात्। यदि किञ्चित् एकेन अध्यापितं किञ्चित् अपरेण अध्यापितं एवं प्रयोगैक्यम् एव तावत् तत्र अभिप्रेतमस्ति। और प्रयोगैक्ये भी
यदि उच्येत अध्यापयिता एव स्वाचार्यक सिद्ध्यर्थम अध्ययने अध्ययनेन अध्ययनेन माणवकस्य माणवकस्यानादिकं प्रदर्श्य तं प्रवर्तयेत् इति। तथा सति तो अध्यापकः एकेन उपनीतः अपरेण अध्यापितं यः उपनीतः यः अध्यापयति अध्यापयिता एव स्वस्य आचार्यकसिद्ध्यर्थम् अध्यापकः एव आत्मनः आचार्यकसिद्ध्यर्थम् अध्ययनेन माणवकस्य अर्थज्ञानादिफलं प्रदर्श्य तं प्रवर्तयेत्। तथा सति तस्य स्वाधिकारे एव प्रवर्तकस्य नाध्यापनविधिः। एवं तस्य यः अध्यापयिता आचार्यः तस्य स्वाधिकारे एव तत्र प्रवर्तकः। अध्यापनविधिः अत्र अध्यापयित उपनीयतु यः शिष्यं वेदान् वेदम् अध्यापयेत्। तो ये अनया अध्यापन विधि अत्र प्रवर्तकः न भविष्यति। तस्य स्वाधिकारः आचार्यः यदि इच्छेत् चेत् न अध्यापकेन स्वस्याध्यापनफलसिद्ध्यर्थं माणवकः तदीय अधिकारप्रदर्शनेन अध्ययने प्रवर्त्यत। अध्यापकेन अध्यापनफलसिद्ध्यर्थं माणवकः तदीय अधिकारप्रदर्शनेन अध्ययने प्रवर्त्यत इति एतावता तस्य अध्यापनविधि प्रयुक्तत्वसिद्धिः। अध्यापकत्व विधि प्रयुक्तत्वम् अध्यापकस्य भविष्यति। स्वाध्यायो ध्येतव्यः यद् नित्यप्राप्तविधिः तत्तु अध्येता विषयः यः तद्विषयम्। तस्मात् अच्छा स्वाधिकारं प्रदर्श्य द्रव्यार्जन प्रवृत्तैः याजकैः निपातः स्वाधिकारं प्रदर्श्य स्थपतिष्ठौ प्रवर्त्यत इति। द्रव्यार्जनप्रवृत्तैर्याजकैर्निषादः स्वाधिकारं प्रदर्श्य स्थपतिष्ठौ प्रवर्त्यत। स्थापत्ययज्ञे निषादराजस्य अधिकारः भवति। तो तत् कथं भवति? द्रव्यार्जनप्रवृत्तैर्याजकैः ये द्रव्यम् उपार्जयितुम् इच्छन्ति याजकाः यः निषादः स्वाधिकारं प्रदर्श्य स्वाधिकारे याजकैः स्वाधिकारः प्रदर्श्यते। वयं यत्र वेदे यदा लिखितं शास्त्रे स्थापत्ययागे यागे निषादराजः निषादं स्वाधिकारं प्रदर्श्य स्थपतिष्ठौ प्रवर्त्यत। स्थपति इष्टिः भवति स्थपति इष्टिः तस्मिन् निषादं वा प्रवर्तयति। तत्र निषादः एव लिखितं। तत्र सर्वेषां निषादानां तत्र नास्ति प्रवर्तकत्वं प्रवर्त्यत्वम्। अतएव निषादराजः इति शास्त्रे लिखितम्। स्थपति इत्यष्टौ प्रवर्त्यत इति स्थपतिष्ठेरपि द्रव्यार्जनविधिप्रयुक्तत्व प्रसंगात्। तो स्थपतिष्ठेरपि द्रव्यार्जनविधिप्रयुक्तत्व प्रसंगात्। तो द्रव्यार्जनविधिरपि भवति। द्रव्यार्जनविधिः अपि कश्चित् भविष्यति। द्रव्यार्जनप्रवृत्तिः अपकार्यशतं कृत्वा भ्रियेदिति मनुरब्रवीत्। अपकार्यशतं कृत्वा अपि कुटुम्बं भ्रियेत। तो द्रव्यार्जनविधिः अपि वर्तते गृहस्थानां। तेन द्रव्यार्जनविधिप्रयुक्तत्वप्रसंगात् स्थपतिष्ठे तस्मात् स्थपतिष्ठेरिव अध्ययनस्यापि स्वविधिप्रयुक्तैव अङ्गीकरणीयता। यथा पुरा प्रोक्तं तत् यत् उपनीय अन्येन उपनीतः माणवकः यदि कश्चित् अन्यः अध्यापयेत् अध्यापकेन
तत्र स्वस्य अध्यापनफलसिद्ध्यर्थं यत् माणवकाः अध्याप्यते तत् तस्य स्वाधिकारप्रदर्शनेन अध्ययने प्रवर्त्यत्वं भवति। स्पष्टं जातम्? तस्मात् स्थपतिष्ठेरिव, यथा स्थपतिष्ठे किं भवति, उभयथा प्रयोजनम्। एकशा स्थपतिष्ठेः निषादः द्रव्यार्जनाय प्रवर्तते। द्रव्यार्जनप्रवृत्तिः याजकस्य द्रव्यार्जनप्रवृत्तिरत्र हेतुः। तद्वत् अध्ययनस्यापि स्वविधिप्रयुक्तता एव अङ्गीकरणीयता। स्वविधिप्रयुक्तता एव अध्ययनस्य अङ्गीकरणत्वं। तत्र अध्यापनेन अधिकारितः इति तत्र नास्ति, तन्न अपेक्षते। ननु स्वमते फलरहितोऽध्ययनविधिर्न प्रवर्तक इत्याशङ्का निवारणार्थम् आह। स्वमते अत्र तत् यत्किमपि क्रियते तत् साफल्यम् अपि स्यात्। कथं? ननु स्वमते येषां ये वादिना अत्र वादिन ये किं पूर्वपक्षः भवति, स्वमते रहितोऽध्ययनविधिर्न प्रवर्तक। फलरहित अध्ययनविधि न प्रवर्तते। अर्थज्ञान फलक अर्थज्ञानफलस्य इति अर्थज्ञानफलस्य आचार्यमुखलब्धाक्षर नियमोपासिताचार्यमुखलब्धाक्षर ग्रहणरूपस्य अर्थज्ञानफलस्य वेदाध्ययनस्य अर्थज्ञानफलं किम्? अयम् आशः दृश्यते तावदध्ययनानन्तरम् अक्षरग्रहणपदावधारण प्रणालिकया उपजायमानं वाक्यार्थज्ञानं तदध्ययनस्य फलम्। निरर्थकम् अध्ययनं न भवति। शुकस्थल मूर्खस्थल पठितवत्, शुकस्थल मूर्खस्थल पठितम् अध्ययनं तु निष्फलं भवति। अध्ययनस्य किं फलम्? अर्थज्ञानम्। अर्थज्ञान तावद् अर्थज्ञानप्रणाली किम्? आदौ अध्ययनम्, अध्ययनानन्तरम् अक्षरग्रहणम्, अक्षरग्रहणानन्तरं पदावधारणं, पदसङ्गतिः, तदनन्तरं पदार्थज्ञानं। कश्चित् ये वर्तते आवहणिका सूक्तिः अपि वर्तते। विद्वांसः पदमिच्छन्ति, अर्थमिच्छन्ति पंडिताः, नार्यः स्वरमिच्छन्ति। वेदाध्ययने कः किम् इत्यस्य कश्चित् वर्णम् उच्चारणं नार्यः स्वरमिच्छन्ति, पदमिच्छन्ति पंडिता, विद्वांसः अर्थमिच्छन्ति। तो अस्य एवं तारतम्यः प्रणालिका वर्तते। अध्ययनं, तदनन्तरम् अक्षरग्रहणं, तदनन्तरं पदावधारणं, तदनन्तरं पदार्थज्ञान। अनया प्रणालिकया उपजायमानं वाक्यार्थज्ञानं तदध्ययनस्य फलम्। नैषधेऽपि वर्तते न अधीतिबोधाचरणप्रचारणे तत्र, किन्तु तत्र संगति भवति वा न? तत्र अधीतिबोधाचरणप्रचारणैः इति तत्र बोधः अधीतेर्यद्बोधः तस्य आचरणस्य प्रचारः तु अग्रे भविष्यति। अत्र अधीतिबोधः केवलम् अधीतिबोधः, अधीतस्य बोधः तस्य ज्ञानम् अध्ययनस्य फलम् इति एतावता स्थापितम्। तत्कामो अधिकारी सोऽध्ययनविधौ न श्रूयत इति चेत् किमध्यापनविधौ आचार्यकामः श्रूयते, तत्कामोऽधिकारी सोऽध्ययनविधौ न श्रूयत। तो तत्कामः तत् अर्थज्ञानफलम् अर्थज्ञानं मे स्यात् इति अधिकारी, अर्थज्ञानस्य अधिकारी अध्ययनविधौ न श्रूयते। स्वाध्यायोऽध्येतव्यः इति अध्ययनविधिः ये शक्या भाष्ये तु वर्तते। छान्दोग्योपनिषत् भाष्ये भगवत्पूज्यपादैः उक्तं शक्या अन्यानपि ऋगादीनभ्यस्य समावर्तनानन्तरं
स्वशाखामधीत्य शक्त्या अन्यान्य ऋगादीन् अभ्यस्य ऋग्वेदादीन अन्यशाखीयानामपि अध्ययनं क्रियते किन्तु स्वशाखाध्ययनं तस्य च अर्थज्ञानम् इति सर्वथा अपेक्षते एव। प्रतीयमानमध्यापनद्वारा वाच्यम् इति तत्कामस्तत्राधिकारी कल्प्यत इति एतादृशी कल्पना सरणिस्तु प्रकृते न दण्डवारिता। उपनयनस्य किं न श्रूयत तत्कामो अधिकारी स्वाध्ययनविधौ अध्ययनविधिः यद् वर्तते स्वाध्यायोऽध्येतव्यः तत्र अर्थः अध्ययनविधिः इत्यत्र ब्राह्मणेन निष्कारणो षडङ्गो वेदो धियो ज्ञेयश्च इति यास्कपठितं यद्वा श्रुतिः वर्तते ब्राह्मणेन तत्कामो अधिकारी स्वाध्ययनविधौ न श्रूयते अर्थज्ञान वाक्यार्थज्ञाने तदधिकारी अध्ययनविधौ न श्रूयते तन्न लिखितं केवलं स्वाध्यायोऽध्येतव्य इत्येव लिखितम् और सन्ति बहवः श्रुति तत्र श्रूयत इति चेत् किमध्यापनविधौ आचार्यकामः श्रूयते किमध्यापनविधौ आचार्यकामः श्रूयते उपनयनस्य आत्मनेपदबलाद् आचार्यकहेतुत्वं प्रतीयमानमध्यापनद्वारा वाच्यम् इति तत्कामस्तत्राधिकारी कल्प्यत इति एतादृशी कल्पना सरणिस्तु प्रकृते न दण्डवारिता। उपनयनस्य आत्मनेपदबलात् आचार्यकहेतुत्वम् आचार्यमुखादेव प्रत्येतव्यम् इति प्रतीयमानम् अध्यापनद्वारा वाच्यम् इति तत्कामः तत्राधिकारी कल्प्यत इति एतादृशी कल्पना सरणिः प्रकृते न दण्डवारिता। न केनापि यष्टिका हस्तेन ईदृशी कल्पना सरणिः निवारितुं न शक्यते। ननु बालस्य अर्थज्ञानकामना न संभवति इति चेत् मा भूत्। बालकः या बालकः अधीयानः लिखेतूर्जयित्वा इति जोघोषन् किमस्य अर्थः किमस्ति इति अन्यथापि स आचार्यं प्रष्टुं न शक्नोति। आचार्येण तु कुट्यते यदि मन्त्रः सम्यक् कण्ठस्थं न करोति इदानीं त्वया केवलम् अक्षरग्रहणम् एव क्रियते देवतया उच्चारणीयतं बहु वितण्डा न क्रियताम् या आचार्येण भीष्यते तो बालकस्य तादृश न संभवति न भवति अर्थज्ञानकामना बालानां न संभवति चेत् मा भूत्। बालाधिकारिषु पित्रादिषु सा संभवति। पित्रा अध्येत्री वर्गमध्यस्थे पुत्राध्ययनं यद्भवति तत्र मम बालकः पुत्रः पुत्रस्य अर्थज्ञानं च भूयात् इति पिता एवं बालस्य हितकारिषु पित्रादिषु च एवं विधा कल्पना एवं विधा कामना शक्यते। न चेवं सति बालस्य स्वाधिकारः प्रवर्तको न स्यात् इति शङ्कनीयम्। यदि एवं न भवति तो बालस्य स्वाधिकारः प्रवर्तकः न स्यात् इति एवं न शङ्कनीयम्। आमयाविनं बालम् आमयाविनं रोगे आमयाविनं बालं भिषग्भिः पित्रादिभिस्तदपेक्षितफलान्तर प्रतिपादनेन उपायेन वा अनुष्ठाप्यमानायाम् औषधसेवायाम् इव अध्ययनेऽपि तथानुष्ठाप्यमाने बालस्यैव विधियुक्तं फलं न भवतु इति पित्रादि अभिसन्धि सत्त्वेन तदधिकारस्य एव प्रवर्तकत्वसिद्धेः तदधिकारस्य एव प्रवर्तकत्वसिद्धेः। अन्यथा पित्रादिभिरनुष्ठाप्यमाने संध्यावन्दनादौ अपि बाल्यस्य अधिकारः प्रयोजकः न स्यात्। यदि च प्रवर्तककामनया अनुष्ठातृगतयैव भाव्यम् इति नियमः
तदानीम् आचार्यककामनया अपि गतया अध्ययनानुष्ठानं न सिद्ध्येत। आचार्यककामनया अपि गतया अध्ययनानुष्ठानं न सिद्ध्येत। यदि पित्रादिभिरनुष्ठाप्यमाने संध्यावन्दनादौ अपि बालकस्य अधिकारः प्रयोजकः न स्यात्, यथा अध्ययनादौ अर्थज्ञाने न भवति, अर्थज्ञानकामनाया न भवति, तथा पित्रादिभिः अनुष्ठाप्यमाने बालकः अनुष्ठाप्यते संध्या उपास्वभो, तत्रापि बालस्य अधिकारः प्रयोजको न स्यात्। यदि च प्रवर्तककामनया गतया एव भाव्यम् इति नियमः, तदानीम् आचार्यककामनया अपि अध्यापकगतया अध्ययनानुष्ठानं न सिद्ध्येत। अपि च ये स्पष्टं जातम्, यदि च प्रवर्तककामनया अनुष्ठात्र गत एव भाव्यम् इति नियमः, यः अनुष्ठाता अत्र अस्मिन् विषये बालः अनुष्ठाता, तो प्रवर्तककामनया अनुष्ठात्र गतम् एव भाव्यम् इति नियमः यदि, तदानीम् आचार्यकामनया अपि अध्यापकगतया अध्ययनानुष्ठानं न सिद्ध्येत। तत्र अर्थज्ञानविषये काचित् प्रहसनिका वर्तते। ये निर्गता किम्? ये किं नामधेय? ये नहीं, रामसलाही द्विवेद महाभाग दिवाकर जी तो सन्ति, रामसलाही जी न आगतः। वेदम् अध्याप्यमानः यदानीं वेदाध्ययनं भवति, तदानीं वैयाकरणगुरुः तत्र समुपसृत्य बालकम् अभिमन्त्रते। व्याकरणज्ञानं विना यदि असौ वेदमात्रं अनेन माणवकेन जो घुष्यते, तव अर्थज्ञानं विना वृथा परिश्रमः वृथा भविष्यति। अतः स बालकम् आमन्त्रयति कि भोः मम कक्षायाम् आगत्य सर्वादौ व्याकरणम् अधीः। तो अर्थज्ञाने पित्रादिभिरनुष्ठानद्वारा धन पशु पुत्र स्वर्गादि साधनत्वेन बोध्यमाने बालस्यापि कामना संभवति। बालः अपि कदाचित् ये अर्थं जानन्ति, ये केवलं पाठमात्रं कुर्वन्ति, केवल शुकस्थलं मूर्खस्थलं पठितम् एव येषां वेदाध्ययनं, ते कदाचित् अर्थज्ञाने तान् अपेक्ष्य ये अर्थज्ञानिनः व्याख्यानादौ वेदार्थं जानन्ति, वाक्य तत्र किं शास्त्रार्थादौ ये अर्थज्ञानपूर्वकं स्वकीयं वेदज्ञानं ज्ञापयन्ति, ते पुष्कलं दक्षिणां प्राप्नुवन्ति। तेषां राज्यैः श्रेष्ठैः नागरिकैः बहु सत्क्रियन्ते। धनपशुपुत्र स्वर्गादि साधनत्वेन बोध्यमाने बालस्यापि कामना संभवति। तर्हि अहमपि वेदम् अधीत्य तदनन्तरं तस्य अर्थज्ञानम् आसाद्य अहमपि आढ्यः पशुपुत्र स्वर्गादीनि मम भविष्यन्ति इति बालकस्य अपि कामना भवति। तत्र प्रेरकत्वेन हेतुः। ननु कामना विषय ज्ञानौ अवच्छेदकत्वेन अपठ्यताम्। ननु कामना विषय ज्ञानावच्छेदकत्वेन अर्थस्य ज्ञाततया वक्तव्यत्वात् पुनस्तज्ञाने कामना न संभवति इति चेत् न। सामान्य ज्ञाने सत्यपि विशेष ज्ञाने कामनोदय संभवात् सर्वत्र सामान्य ज्ञानस्यैव विशेष जिज्ञासा हेतुत्वात् अन्यथा शास्त्रार्थ जिज्ञासया शास्त्र श्रवणादि प्रवृत्ति उच्छेदक प्रसंगात् सर्वत्र सामान्य ज्ञानस्य विशेष ज्ञान हेतुत्वात् सामान्य ज्ञानम् अर्थज्ञानं विना केवल अक्षरग्रहणं मात्रं यद् भवति तत् सामान्य, तत्पूर्वकम् अर्थग्रहणं भवति। अन्यथा शास्त्रार्थ जिज्ञासया शास्त्रश्रवणादि प्रवृत्ति उच्छेद प्रसंगात्। शास्त्रार्थमेव जनाः
जानीयुः और शास्त्र श्रवणम् अक्षर प्रतिग्रहण शास्त्र अक्षर ग्रहणं न भविष्यति कस्य एवं तस्य शास्त्र श्रवणे कस्यापि प्रवृत्तिर्न भविष्यति। न भविष्यति। सर्वार्थ ज्ञाने सर्वथा अर्थ ज्ञाने अध्ययन प्रवृत्ति उपयोग सर्वार्थ ज्ञाने अध्ययन प्रवृत्ति उपयोगिनी कामना संभवत्येव। प्रत्युत आचार्यक एव कामना न संभवति। अलौकिकातिशयत्वेन अभ्युपगतस्य तस्य पुमर्थत्वागमनम् अवगमात्। ऋत्विक् श्वशुर पितृव्य मातुलानां तु यवीयसां प्रत्युत्थानमित्यादि इत्यादौ ऋत्विक् श्वशुर पितृव्यादि पदानां यथा स्रौवयौवन संबंधमात्रं प्रवृत्ति निमित्तं पूजा विशेष हेतुश्च तथैव आचार्याय दक्षिणां दद्यात् इति आदौ आचार्यपदस्य अपि उपनयन पूर्वकाध्यापन कर्तृत्व रूप मौघ संबंध मात्रं प्रवृत्ति निमित्तं मौघ संबंध मात्रम्। अच्छा, समरूप मौख संबंध मात्रं प्रवृत्ति निमित्तं तदेव च तदर्थ पूजा विशेष हेतु इति उपपत्तया तदन्यस्य कस्यचित् अलौकिकातिशयस्य दक्षिणादान हेतुत्व कल्पनायां प्रमाणाभावात् उपनीयतु यशिष्यम् आदि स्मृतिरपि स्पष्टं जातम्। ऋत्विक श्वशुरो पितृव्य मातुलानां यवीयसां ये किम् ऊर्ध्व यूना वृद्ध उपागते क्या श्लोकः किं वर्तते? उत्क्रामन्ति यूना वृद्ध उपागते। यदि कश्चित् वृद्धः पुरोवर्ती युवकः तिष्ठेत तस्य प्राणाः उत्क्रामन्ते। यूना वृद्ध उपागते एका स्मृति। एवं ऋत्विक श्वशुर पितृव्य मातुलानां यवीयसां प्रत्युत्थानम् इत्यादौ ऋत्विक श्वशुर प्रतिव्यादि पदानां तथा स्रव यौवन संबंध मात्रं प्रवृत्ति निमित्तम्। ये ऋत्विक श्वशुर पितृव्य मातुल प्रभृतीनां येषां स्रव यौन संबंध मात्रं स्रव यज्ञादिषु यत् श्रुवासं स्रव संबंध ये वृणीता ऋत्विक तेषाम् आगमने उत्थानं भवति। तेषां पूजा विशेष हेतुश्च तत्रैव आचार्याय यथा अस्य विधानं भवति प्रवृत्ति निमित्तं तद्वत् पूजा विशेष हेतुश्च तथैव आचार्याय दक्षिणां दद्यादिति आचार्याय आचार्यपदस्य अपि उपनयन पूर्वकाध्यापन कर्तृत्वं कश्चित् सम्बन्धमात्रं प्रवृत्तिनिमित्तं तदैव तदर्थ पूजा विशेष हेतु रित्युपपत्या तदन्यस्य कस्यचित् अलौकिकातिशयस्य दक्षिणादान हेतुत्व कल्पनायां प्रमाणाभावात्। तो प्रमाण यथा दक्षिणादाने हेतुः कश्चित् अन्यः अलौकिकं न भवति, दक्षिणादाने हेतुः प्रमाणाभावः कश्चित् अलौकिकातिशय तत्र हेतुः नास्ति। यथा प्रत्युत्थान इत्यादि विधिर्वर्तते तद्वदाचार्याय दक्षिणां दद्यात् इति तत्र उपनीयतु यः शिष्यम् इत्यादि स्मृतेरपि त्रिशुक्लः क्षीणवृत्तिश्च गृणालु सकलेन्द्रिय। त्रिशुक्लः भवतां मते वृत्त जाति वृत्त अभिजनी शुक्लः त्रिशुक्लः किम्? शब्द प्रवृत्ति निमित्त नहीं त्रिशुक्ल त्रिशुक्लः पुरा अस्मिन् अपि आगतः अस्मिन् आयुर्वेद संहितायां
ये मातृतः आचार्यतः, मातृतः पितृतः आचार्यतः शुद्धः इति त्रिशुक्ल इति पदेन यद्वा विद्यावृत्त श्रुत विद्यावृत्त अभिजनादिभिः त्रिशुक्लः क्षीणवृत्तिश्च घृणालुः सकलेन्द्रियः वियुक्तो यो निषेधेभ्यः ब्राह्मणः पात्रम् उच्यते। दक्षिणाया पात्रः त्रिशुक्लः, मातृतः पितृतः आचार्यतः शुद्धः। क्षीणवृत्तिः क्वचित् यस्य वृत्तिः अपगता यद्वा क्वचित् वृत्तिर्भवति स्ववृत्तिः नीचसेवनं कस्यचित् क्वचित् नौकरी पदवाच्यं यः न करोति। क्षीणवृत्तिश्च घृणालुः सकलेन्द्रियः घृणालुः दयावान् सकलेन्द्रियः वियुक्तः सकलेन्द्रिय अवहितकरणेन्द्रिय संचारवान् वियुक्तो यो निषेधेभ्यः निषिद्धात् यः वियुक्तः निषिद्धे न रतः स ब्राह्मणः पात्रम् उच्यते। तस्मै दानं दीयते, दक्षिणा वा दीयते इत्यादि स्मृतेरिव शब्द प्रवृत्ति निमित्त मात्र प्रदर्शन परत्वात्। अग्रे ननु परत्वात् ननु तथाप्यध्ययने अर्थज्ञान हेतुत्वस्य प्राप्तवान् न विधिः संभवति इति चेन्न अपूर्व विद्य संभवेपि नियम विधि संभवात्। पुस्तक निरीक्षणादिनापि पदावधारणादिपूर्वकम् अर्थज्ञान संभवेन अध्ययनस्य अवहननादिवत् पक्षे प्राप्तत्वात् अवहननादि नियमवत् अध्ययन नियमस्य कृत्यर्थं न संभवति। अध्ययनस्य कृत्वाङ्गत्वा भावादिति चेत् मा भूत्। द्रव्यार्जन नियमवत् पुरुषार्थोस्तु याजनाध्यापन प्रतिग्रहेर्ब्राह्मणो धनमार्जयेत् इति द्रव्यार्जनोपाय नियमो हि न कृत्यर्थः याजनादीनां कृतत्वंगा भावात्। किन्तु उपायान्तरेण धनमार्जयन् प्रत्यवैति इत्येवं पुरुषार्थः। उपायान्तरेण धनम् आर्जयन् प्रत्यवैति उपायान्तरेण ब्राह्मणेन याजनाध्यापन प्रतिग्रहेर ब्राह्मणो धनमार्जयेत्। ब्राह्मणः अध्यापनं कुर्यात् और प्रतिदानं यज्ञयाजन एभ्यः ब्राह्मणः धनम् अर्जयेत्। व्यतिरिक्तेभ्यः उपायेभ्यः यद् धनम् आर्जयति स प्रत्यव नारकी इति पुरुषार्थः इत्येवं पुरुषार्थः। एवं द्रव्यार्जनोपाय एव विद्यार्जनोपाये पुरुषार्थ इति युक्तम्। यथा द्रव्योपार्जनाय विधिर्वर्तते तद् विद्यार्जनोपायः अपि प्रोक्त। अष्टवर्षं ब्राह्मणं उपनयीत तमध्यापयीत इत्यादि यत् विद्योपार्जनोपायेऽपि नियमः पुरुषार्थः। अविदानीं साम्प्रतिकानां वर्णनं वर्तते। ननु सर्वशाखां नातु उपसंहारापेक्ष कृतानुष्ठानोपयुक्तायां विद्यायाम् अध्ययनम् एव उपाय इति नियन्तुं न शक्यते। सर्वशाखा अध्ययन संभवात्। कः वराकः सर्व इदानीं केचन एव सन्ति। नामतः एकः केचन एव सन्ति स्ववेदशाखां सम्पूर्णं यैः कण्ठस्थं कृतम् अधीतं। तद्वत्
सर्वेषां शाखानाम् अध्ययनं कः कर्तुं शक्नोति? ये सर्वशाखाम्नात् उपसंहार अपेक्षया क्रतुनुष्ठानोपयुक्तायां विद्यायाम् अध्ययनम् एव उपाय इति नियन्तुं न शक्यते। तत्र अन्ये भवन्ति होतारः, अध्वरयवः, उद्गातारः, सर्वे तत्तत् वेदेषु निष्णाताः वेदशाखानुसारम् एव यज्ञकर्मसु नियुज्यन्ते। स्वाध्यायो ध्येतव्य इति स्वशाखामात्र एव अध्ययनविधानाच्च इति चेत् सत्यम्। प्राप्यते स्वाध्यायो ध्येतव्यः अत्र स्ववेदशाखामात्रम् अत्र अभिप्रेतम्। स्वाध्यायो ध्येतव्यः इति सत्यं चेत् सत्यं शोभनं स्वशाखार्थज्ञानरूपविद्यांश एव अध्ययननियमः। अर्थज्ञानमुखेन अध्ययनं नाम केवलम् अध्ययनम् अक्षरग्रहणम् एव तावत् अत्र अध्ययनपदेन न स्वीकृतम्। अर्थम् एव मुख्यम्। अध्ययनफलम् अर्थज्ञानम्। स्वशाखार्थज्ञानरूप विद्यांश एव अध्ययननियमः। परशाखार्थज्ञानरूपविद्यांशस्तु कल्पसूत्रोक्त दृष्टवचनाद्युपायान्तरेण भवन् न निवार्यते। केचित् निवार्यते। ते शाखारण्डा इति उपहस्यन्ते। ये स्ववेदशाखायाम् अकृतपरिश्रमाः स्ववेदशाखायाः पारङ्गताः तत्रैव स्वकार्याकार्यविधौ ज्ञानविधौ तत्रैव तं स्ववेदशाखामेव प्रमाणीकुर्वाणाः सन्ति। ते साधवः मन्यन्ते। तद्व्यतिरिक्ते ये शाखान्तरेषु प्रसक्ता ते शाखारण्डा इति पदेन गर्हिता। तो अत्र न निवार्यते। ये किम् अप्पय्य दीक्षित मते कल्पसूत्रोपदृष्टवचनादि उपायान्तरेण भवन् न निवार्यते। अर्थात् परशाखार्थज्ञानरूपविद्यांशः अपि स्यात्। विद्यांश इति अनेन उभयोः कार्त्स्नेन अध्ययनं निवारितम्। विद्यायाः अंशमात्रम्। स्वशाखा अर्थज्ञानरूपविद्यांश एव अध्ययननियमः। परशाखा अर्थज्ञानरूपविद्यांशस्तु कल्पसूत्रोक्त सूत्रोत्कृष्टवचनादि उपायान्तरेण भवन् न निवार्यते। एवं तर्हि अध्ययनरहितस्य शूद्रस्यापि उपायान्तरेण विद्यार्जनसम्भवात् कृत्वधिकारः स्यात्। ये अस्य शूद्राध्ययनम् इति कथयन्ति स्म। अस्माकं स्वामिवर्याः आसन्, स्वामी विवेकानन्द तीर्थकरणाः। तैः नित्यवत् तो तर्हि एवं अग्रे पठ्यताम्। एवं तर्हि अध्ययनरहितस्य शूद्रस्यापि उपायान्तरेण विद्यार्जनसम्भवात् कृत्वधिकारः स्यात्। नित्यवद् अनुष्ठेय अध्ययनलब्धविद्येषु त्रैवर्णिकेषु चरितार्थाः क्रतुविद्ययो न शूद्रस्य उपायान्तरेण विद्याम् आक्षेपन्ति इति मीमांसकप्रवादः उक्तं चाधिकारलक्षणे शूद्रस्य क्रतुविधयो न शूद्रस्य उपायान्तरेण विद्याम् आक्षेपन्ति। मीमांसामते किं साधु वर्तते? अत्र तु किं तदभावाभिलापात् च ब्रह्मसूत्रे शुगस्तदनादरश्रवणात् तदभावाभिलापात् च शूद्रस्य अपि उपायान्तरेण विद्यार्जनसम्भवात्। विद्यार्जन ये शूद्रस्य भवति, उपायान्तरेण तु न भवति, किन्तु श्रीचरणः अद्य तु सर्वेपि यूट्यूब् माध्यमेन सर्वेपि वेदाध्ययनात् सर्वेषां भवति, किन्तु तथापि तत्र निवारितं
तत्र त्रैवर्णिकानां परशाखार्थज्ञानम् उपायान्तरेण अभ्युपगम्यते तदा शूद्रस्यापि अनिवार्यः कृत्वधिकारः। यदि तद् एकः केवलम् एकस्मिन्नेव सूत्रे प्रतिवेद उपनयनं भवति, एकस्मिन् शाखायाम् उपनीतः शाखायां तेषां प्रातिशाख्य और प्रतिज्ञासूत्रादि अध्ययनं विना एव यदि तेषां शाखीयानाम् अपि अध्ययनं कुर्यात् चेत् तस्य तत्र यदि तस्य तादृशम् अध्ययनं यदि विहितम् अनिवारितं तर्हि शूद्रस्य सर्वापि शाखा परशाखा इत्युपायान्तरेण तस्य अर्थज्ञानोपपत्तिः शूद्रस्यापि अनिवार्यः कृत्वधिकारः। त्रैवर्णिकानां परशाखार्थज्ञानोपायान्तरेण अभ्युपगम्यते। तत्र प्रतिवेदे प्रतिशाखायां पुनः तस्य अध्ययन इत्यादि विना एव अन्यशाखानाम् अपि ज्ञानं भवति। यथा तो तद्वत् अस्यापि अनिवार्यं निवारितुं न शक्यते। न च तस्य विद्या संभवेपि वसन्तादिवाक्यविहिता आधान साध्य अग्न्याभावात्। तो कृत्वधिकारः शूद्रस्य एताम् अश्यमते अवैद्यत्वात् अभावः कर्मणि स्यादिति मीमांसकप्रवादः। क्रतुविधयो न शूद्रस्य उपायान्तरेण विद्याम् आक्षिपन्ति इति हि मीमांसाप्रवादः। उपायान्तरेण शूद्रः यदि विद्याम् अधिगच्छेत् तत्र मीमांसकाः नैव असन्तुष्टाः। त्रैवर्णिकानां परशाखार्थे किन्तु त्रैवर्णिकानां कृते कश्चित् निर्बन्धः अस्ति। शूद्रस्य सर्वापि शाखा परशाखा इत्युपायान्तरेण तस्य तदर्थज्ञानोपपत्तेः न च तस्य विद्या संभवेपि तस्य न च तस्य विद्या संभवेपि वसन्तादिवाक्ये वसन्ते ब्राह्मणः अग्निं आदधीत क्षत्रियः ग्रीष्मे राजन्यः शरदि वैश्यः इत्यादि तो तत्र एतेषाम् उल्लेखः नास्ति। तत्र अभावात् कृत्वनधिकारः सिद्ध्येत्। एवं भविष्यति तन्न वाच्यं न च विद्या न च तस्य विद्या संभवेपि वसन्तादिवाक्यविहित आधान साध्य अग्न्याभावात् कृत्वनधिकारः सिद्ध्येत् इति वाच्यं वादिना शंका क्रियते। तथापि रथकारस्य तदधिकारा निवारणात् रथकारस्य अधिकारः भवति किम् अज्ञाधाने तदधिकार अनिराकरणात् तदधिकार अनिवारणात् ये रथकारः क्षत्ता भवति। रथकारः वर्षासु रथकार आदधीत। अच्छा तत्र रथकारस्य वर्षास्वज्ञाधानस्य किन्तु रथकारः स्वयं आदधाति अथवा अन्येभ्यः तस्य आधावयति तस्य आधानविधानात् इति चेत् मैवम् स्वाध्यायो ध्येतव्य इति तो स्वाध्यायानन्तरं विहितदारपरिग्रहः समावर्तितः दारपरिग्रहः पूर्वम् एव अग्न्याधानं भवति। तो तत् रथकारस्य और एतेषाम् एवं न शक्यते। स्वशाखामात्राध्ययनविधिनियमरूपत्वेऽपि अपशूद्राधिकरणे शूद्राणां अनधिकारसिद्धेः उपपादयिष्यमाणत्वात्। अग्रे अपशूद्राधिकरणे संस्कारपरामर्शात् तदभावाभिलापात् च तस्माद् अर्थज्ञानार्थत्वेऽपि अध्ययने उपपद्यत एव प्रत्युत अध्यापन एव पराभ्युपगतो अपूर्व विधि नोपपद्यते। याजन प्रतिग्रहवत् तस्य वृत्त्यर्थत्वेन प्राप्तत्वात् अर्थज्ञानस्य न चाचार्यकार्थत्वेन तद्विधिः आचार्यस्य अर्थकत्वेन तत्सिद्धिः नास्ति
तस्या पुमर्थत्वस्य प्रामाणिकत्वस्य चोक्तत्वादिति। आचार्य तत्र पुमर्थस्य पुमर्थत्वस्य अपुमर्थत्वस्य अप्रामाणिकत्वात् आचार्यक अर्थत्वेन तद्विधि न भवति। अर्थज्ञान स्वाध्याय विधि तस्य अपमर्थत्वस्य प्रामाणिकत्वस्य चोक्तत्वात् पुरा प्रोक्तम् अस्यैव बहु आसीत्। आत्मनेपदम् इत्यस्य उपनीय वेदान् अध्यापयेत अध्ययेत। अध्ययनस्य अर्थज्ञानफलकत्वे हेत्वन्तरगर्भविशेषणपूर्वकं विशेष्यं निर्दिशति वेदाध्ययनस्य इति। वेदाध्ययनस्य ब्रह्मविचारात् पूर्वभावित्वं धर्मपत्नोऽपि वेदैकसिद्धत्वात् अनधिकृतवेदस्य तद्विचारानुपपत्तेः। तो अस्माकम् अपि स्वाध्यायानन्तर्यं तु यावत् सामान्यम् इति अस्मद्भाष्यकाराः अपि वेदाध्ययनस्य अच्छा अयस्मयादीनि छन्दसि व्याकरणसूत्रगत छन्दशब्दवत् अत्रत्य वेदशब्द सांगवेद परः अन्यथा वेद विशेषण वैयर्थ्यात्। ध्यानि अथातो अतः इति शब्दस्य यत् कृत्स्न वेदार्थः यत् प्रोक्तम् अवोपेतम् अंगसहितः नो चेत् वेद विशेषण वैयर्थ्यात् व्याकरणसूत्रगत यथा अयस्मयादीनि छन्दसि अत्र छन्दसि इति छन्दशब्द वद अत्र वेदशब्द सांगत्वे सांगवेदपरः स्वाध्यायो ध्येतव्य इति विधिविषयत्व उक्त्यैव अध्ययनस्य वेदविषयकत्वसिद्धेः। अध्ययनं वेदविषयकः सविशेषणनिर्देशस्य चायमभिप्रायः षडङ्गो वेदो ध्येयः वेदांगानि समस्तानि कृष्णपक्षेषु संपठेद इत्यादि स्मृतिः सांगवेदाध्ययनं विधीयत इति व्याकरणादिरूप अंगाध्ययन विधानानि अन्यथा अनुपपत्या वेदाध्ययनस्य अर्थज्ञानं फलम् इति सिद्ध्यति। वेदाध्ययनस्य अर्थज्ञानं फलम् इति सिद्ध्यति। अकिंचित्करस्य अंगत्वायोगात् स्वरवर्णादिनिर्णायक शिक्षादि प्रकृति प्रत्ययविभागादिभिरर्थ अवधारणोपायभूतस्य व्याकरणादिर् वेदाध्ययन स्वरूपोपकारकत्वासंभवेन फलोपकारकत्वस्य वक्तव्यत्वात् अर्थज्ञानात् अन्यत्र फले तस्य प्रकृति प्रत्ययविभागादि दृष्टद्वारेण उपकारत्वासंभवात्। दृष्टस्य व्याकरणादि फलस्य द्वारत्व संभवे अदृष्टद्वार कल्पना योगात् च। केवलम् अंगानाम् एव वेदार्थ फलत्वं न भवति। कृष्णन जी सन्ति किम्? आम् नष्लङ्गवेदोऽध्ययः अकिंचितकरस्य अंगत्वायोगात् अकिंचितकरस्य अंगत्वायोगात् यत्तत्र अकिंचितकरं यदि अंगम तर्हि तस्य अर्थज्ञाने परिवसेयत्वं स्यात्। यदि यद्नैवं तन्नैवं व्याकरणादिरूप अंगाध्ययन विधान अन्यथा अनुपपत्या वेदार्थज्ञानफलम् इति सिद्ध्यति। अकिंचितकरस्य अंगत्वायोगात् वर्णादिनिर्णायक शीक्षादिवत् प्रकृति प्रत्यय विभागादिभिः अर्थावधारणोपायभूतस्य तस्य व्याकरणादेः वेदाध्ययनस्वरूपकारकत्वासंभवेन फलोपकारकत्वस्य वक्तव्यत्वात्
अर्थज्ञानात् अन्यत्र फले तस्य प्रकृतिप्रत्ययविभागादिदृष्टद्वारेणोपकारकत्वा संभवात् दृष्टस्य व्याकरणादिफलस्य द्वारत्वसंभवे अदृष्टद्वारकल्पना योगाच्च। ननु सांगध्ययनस्य एव अर्थज्ञान फलम् इति सिद्ध्यति। षडंगो वेदो ध्येय इत्यादि स्मृतिषु व्याकरणादेरध्ययनमात्रं विधीयते न तु तदर्थावगमपर्यन्तम् अध्ययनम्। अतो न दृष्टद्वारलाभ इति चेत् न। प्रकृतिप्रत्ययविभागादिज्ञानफलकस्य व्याकरणादेरङ्गत्वान्यथानुपपत्त्यैव तदध्ययनस्य अर्थज्ञानपर्यन्तत्वसिद्धेः। अन्यथा तस्य अदृष्टार्थाङ्गत्वप्रसङ्गात् कस्य व्याकरणादेः एवं च अंगाध्ययनस्य अर्थज्ञानपर्यन्तत्वात् तन्न्यायेनापि वेदाध्ययनस्य अर्थज्ञानपर्यन्तत्वसिद्धिरिति। एवम् अर्थज्ञानफलकतया स्वाधिकारेण स्वविधिना एव अध्ययनस्य प्रयुक्तिः नाध्यापनविधिना इति तस्य सर्वज्ञानफलकतया स्वाधिकारेण स्वविधिना एव अध्ययनस्य प्रयुक्तिः नाध्यापनविधिना इति तस्य पूर्ववृत्तत्वम् उपपद्यत। स्वविधिना एव अध्ययनं भवति। सर्वप्रतिशाखा प्रतिवेदे अध्यापनविधिः पृथक् पृथक् भवति। ये किं वर्तते भवता ऐतिरेय ब्राह्मणे वेदीयानाम् अध्ययनविधिः वर्तते। तत्र न प्रावृतशिरः न प्रौष्ठपादः न कम्पी न शीतौ एक संपूर्णम् अनुवाक वर्तते। ऐतरेय ब्राह्मण एवं विधं भवति अध्ययनं। तत् स्वविधिनैव अध्ययनस्य प्रयुक्तिरनाध्यापनविधिना इति। एवम् अधीयेत तत्र अध्ययनविधिः वर्तते, अध्यापनविधिः तन्न भवति। तस्य पूर्ववृत्तत्वम् उपपद्यत इत्याह। अध्यापनं तो पूर्ववृत्तत्व अध्यापके सति अध्ययनं भवति। ब्रह्मविचारात् पूर्वभावित्वम् उक्तम्। एवं विधः अध्ययनम् एवं विधम् अध्ययनं पूर्वं स्यात् चेत् तदनन्तरं भवति ब्रह्मविचारः। ब्रह्मविचारात् पूर्वभावित्वं युक्तं कथमध्यापनविधि प्रयुक्तत्वे तस्य पूर्ववृत्तत्वानुपत्ति इति चेत् उच्येत। अध्यापनविधि प्रयुक्तत्वे तस्य पूर्ववृत्तत्वा अनुपपत्तिः कथं? वेदाध्ययनस्य ब्रह्मविचारात् पूर्वभावित्वम्। अत्र ब्रह्मविचार इति पदेन अध्यापनविधि प्रयुक्तत्वे अन्यतो लब्धानुष्ठाने तस्मिन् अर्थज्ञानकामो अधिकारी न कल्पनीयः। विश्वजिदादिषु अनुष्ठानार्थम् एव अधिकारी कल्पनात् विधीनाम् अपि अधिकारी पर्यवसायित्व नियमस्य अप्रामाणिकत्वात्। अन्यथा काम्यविधीनां फलपर्यन्तत्वदर्शनमात्रेण निषेधनैमित्तिकविध्योरपि तत्कल्पना प्रसङ्गात्। एवं च अध्ययनविधेर् अर्थज्ञानपर्यन्तत्वाभावेन विचाराभावे विदुषीभावपर्यन्तस्य अवहननविधेर् आवृत्त्यभाव इव उपपत्तिभाव अभावात् ननु अध्ययनविधिना क्षिप्तो विचारः अपेक्षमाणैराक्षिप्तः स्यादिति चेत् मयो। अच्छा, अत्र ब्रह्मविचारस्य पूर्वभावित्वविषये अत्र वादिना शङ्का गच्छति। तस्य समाधानं श्वः भविष्यति। ॐ स्फटिकरजतवर्णं मौक्तिकीम् अक्षमालाम् अमृतकलशविद्यां ज्ञानमुद्रां कराग्रे दधतमुरगतक्षं त्रिनेत्रं विधृत्य विविधभूषं दक्षिणामूर्तिमीडे। नारायण। प्रणम्यन्ते स्वामीजी। प्रणमामि।